अथ अष्टमोऽध्यायः। श्रीनृसिंहसरस्वत्यवतारः। नामधारक उवाच। ब्रह्मन् कुत्रावतीर्यासौ किं चकारास्य चेष्टितं मायाश्रितस्याप्रमेयं ब्रूहि शुश्रूषवेऽर्थदम्। सिद्ध उवाच। उदग्देशेऽवतीर्णस्य दीनानुद्धर्तुमीशितुः वक्ष्येऽल्पकं साधुयोगी दुर्विभाव्यं हि चेष्टितम्। या श्रीपादोपदेशेन प्रदोषे जमतोषयत् सा प्रेत्योत्तरदेशे स्त्रीर्जाता ब्रह्मकुले मले। धीरूपशीललक्ष्माढ्या सुसंस्कारा गुणान्विता श्रीपादेन पुराम्बेति प्रोक्तत्वात् सा तदाह्वया। शिववृत्तिं माधवाख्यमनुरूपं द्विजं पिता दृष्ट्वा तत्रैव तां तस्मै गृह्योक्तविधिना ददौ। सा पातिव्रत्यमास्थाय भेजेच्छायेव तं पतिम्। प्रदोषेऽपि शिवं पूर्वसंस्कारात् पत्यनुज्ञया स्नेहोऽन्योन्याश्रयो भावबन्धो भूचक्रवाकवत् तयोर्हर्षितयोरेवं गर्भमम्बावरं दधौ। सा सुदोहदलक्ष्माथ तत्त्वज्ञानमुपादिशत् द्विजोऽप्यनुक्रमाच्चक्रे क्रियाः पुंसवनादिकाः। अब्रध्नगेष्टखगसूचितसिद्धिपूर्वप्रव्रज्यके सुसमयेऽथ समोष्णशीते आत्मीयवाच्यपठनेन सतोऽनुगृह्णन्नोङ्कारवाच्य भगवान् स्वयमाविरासीत्। विश्वं तदा भूच्छुभशंसि लोका ओङ्कारमाकर्ण्य सुविस्मिताः स्युः। भावान् सुखेटान् गणकाः सुयोगान् दृष्ट्वा मुदं प्रापुरदृष्टपूर्वान्। त ऊचुर्माधवेदं ते सुकृतद्रुफलं किल श्रीसिद्धयोऽस्य दास्योऽङ्घ्रि स्पर्शवन्निधयोऽनुगाः। नायं गृहीजनोद्धर्ता दृष्ट्या पतितपावनः वन्द्योऽस्यानुग्रहात् कोऽपि भवेन्नैवात्र संशयः। इत्युक्त्वा तेन हृष्टेन पूजितास्ते गृहं ययुः। श्रुत्वाद्भुतं जनुर्द्रष्टुं प्राप्तैर्लोकैः सनेक्षितः तद्रुग्दोषभियैकान्ते गुरुः संस्थाप्य रक्षया तं ररक्षार्भबुद्ध्येशं तन्मायामोहितो हरिम्। भूयान्नरो हरिरिव नरतापाघदैन्यहृत् अयमित्याख्यया चक्रे बालं नरहरिं द्विजः। क्षुच्छान्तिर्नास्य मत्तोतो धात्री वाजापयस्विनी मृग्येत्युक्तेऽम्बयोरोजौ स्पृष्ट्वार्भोध्यदुहत्पयः। तद्बालचेष्टितं चित्रं सदृग्दोषभियानया स्फुटं नाकारिमात्रैव मन्यदप्यद्भुतास्पदम्। बाल्यादिनामर्त्यलिङ्गभाजीहाज्ञानलक्ष्मणां
प्रतीतेर्ब्रह्मतारोपः साक्षात् कैः कल्प्यते कथम्। जातस्त्रैवार्षिकोऽप्येष लीलया भूत्सुमुखवत् खिन्नातस्तत्प्रतीकारानारेभेम्बाद्विजोदितान् सौर्येऽह्यश्वत्थपत्रेन्न भोजनैः कुलपार्चनैः बालोक्तिपाठनैश्चान्यैः सूपायैर्नावदच्छिशुः। वक्तुं श्रोतुं नायमज्ञो मूकश्चेत् कथमोङ्कृतिं श्रुत्वान्योक्तिं ब्रूत इति पितरौ मोहमापतुः। मूकोऽयं नौ श्रमेणालं प्रदोषे शम्भुरर्चितः दिष्ट्यैतत्तत्फलं प्राप्तं संस्कार्योऽसौ कथं न्वतः। ताभ्यामित्युदिते मौञ्ज्यां बद्धायां वक्ष्य इत्यसौ संज्ञया दर्शयत्स्वर्णं व्यकृणोत्तन्मुदेयसः। तदा सञ्जातविश्वासो विप्रानाहूय माधवः मुदा सम्भृतसंभारः सुलग्ने मुमुपानयत्। सुसंस्कृतः कृतस्वस्त्ययनो भुक्तोऽम्बया सह गुरूपदिष्टां सावित्रीमुपनीतोऽयमाददे। गुर्वाश्रुतब्रह्मचारिधर्मो भिक्षां समातरं याचयित्वा जगौ वेदान्न चित्रं वेदवाच्यदः। प्रणम्य पितरौ प्राह विरक्तः प्रव्रजामि भोः अनित्याद्राक्शरीरस्य तदाज्ञां दातुमर्हथः। प्रत्यवायाभिक्रमान्तौ नैव धीमतिधीस्त्वियं मम प्राग्दैहिकाक्षय्या भविष्यन्त्यात्मजा हि वाम्। इत्युक्तेऽम्बा विषीदन्ती तन्माया मोहिताब्रवीत् एक एव सुतस्त्वं मे कथं यासि विहाय माम्। प्रव्रजेद्वेदविद्भुक्तगार्हस्थ्योऽनुक्रमाद्वनात् तत्त्वविद्वासनानाशमनोभङ्गा अतः श्रुताः। श्रीगुरुरुवाच जैह्व्यौपस्थ्यसुखाक्तानां क्रमोऽयं नैव मादृशः प्राक्संस्कारविरक्तस्य जोष्यैः किं मेकयोनिभिः। श्रुतश्रोतव्यनिर्वेदं यास्ये सन्न्यस्य भो ततः संसिद्धिः सुलभा नातः परं कार्यं हि धीमता। कलावायुष्यतं स्वापाध्रियतेऽर्धं तु शेषकम् बाल्ययौवनवृद्धत्वैः पराधीनतया च नुः। स्वप्नवत्सम्पदिष्टाढ्यसंसारो ज्ञानकल्पितः यौवनं पुष्पवच्चायुस्तडिद्वत् क्व धृतिर्बुधे। कालो भ्रूणाञ्छिशून्यूनो वृद्धानार्तान् सुखस्थितान् मूढान् ग्रसत्यपि प्राज्ञान् निःशेषानमरानपि। यदर्थं ममताप्येतज्जलबुद्बुदवद्वपुः मांसास्थिरक्तवद्धिं स्रवञ्चनार्थं त्वगावृतं नभस्मविट्कीटरूपपरिणामं निजानुगम्
तदानुषङ्गिकास्त्र्याद्याः किमुतानर्थहेतवः। देहोचित्सर्वगो जीवश्चिदंशोऽव्ययो ध्रुवः। स्वप्नवत्सुखदुःखादिसम्बन्धो ज्ञानजोऽस्य तु प्रसादात् सद्गुरोः शाब्दपरब्रह्मविदस्त्विदं। छित्त्वा विद्गहनं ज्ञेयज्ञानास्त्रस्वस्थ इद्भवेत्। य उत्तमं ज्ञानपात्रं लब्ध्वा धामाग्रजातिजं नाचरत्यात्मनः श्रेयस्तेनात्मा वञ्चितो ध्रुवम्। तस्मान्नारब्धविघ्ना मे भवतेऽम्बनमोऽपि ते। पुत्रो भविष्यति ध्यानाद्भवाब्धिं मे तरिष्यसि। इत्युक्त्वा दर्शयत्तस्यै स्वं रूपं दिव्यमुत्तमं। साप्यदभ्रदृशा दृष्ट्वा तद्वित्तप्राग्जनिर्जगौ। नमस्ते भगवन् देव प्राग्दृष्टो मर्तुकामया। कुपुत्रया मया सत्वं श्रीपादो मेद्यगोचरः। ब्रह्मापि वेत्ति नो रूपगुणांस्ते मोहितात्वहं। मानुषी त्वां कथं जाने दिष्ट्याद्यज्ञानमर्पितम्। कृतं मत्कुक्षिसम्भूत इति लोकविडम्बनम्। अजब्रह्माण्डकुक्षेन उभयं पावितं कुलं। सत्यसङ्कल्पते विघ्नं मास्तु रूपं स्थिरीकुरु। मयीदं चात्र भोस्थेयं यावत् पुत्रो भविष्यति। तथेत्युक्त्वेष बुद्ध्यासौ स्थित्वा ताभ्यां सुपूजितः। तत्र शिक्षितवान् शिष्यान् विदुषोऽप्येष वेदवाक्। अम्बापि गर्भिणी भूत्वा काले सूतसुतौ शुभौ। सत्रैमासिकयोः शिश्वोः प्राहाम्बां शृणु मेऽम्बभोः। जातौ द्वौ ते भविष्यन्ति पुत्रौ पुत्री च सत्तमाः। देह्याज्ञाम् इति प्रोक्त्वा तदा ज्ञप्तः प्रचक्रमे। रेजे शिरस्त्राणविशोऽभिमूर्धा सुपादुकामण्डितपादपद्मः। काषायवस्त्रावृतपेशलाङ्गः कौपीनधृग्दण्डकरस्मितास्यः। क्षमस्वार्भबुद्ध्या मया जापराद्धमिति व्याहरन्तीं सतीं 30 पुनर्दर्शनं मेस्तु सान्निध्यमम्ब स्मृता वित्थमुक्त्वा ययौ तां निवर्त्य। नायं मर्त्योऽस्तीश एनं नता स्म एवं सद्भिस्तूयमानो मुनीनः। योगीशोऽपि द्राग्बदर्याश्रमं सद्द्रष्टुं काशीं प्रापवेशान्मुमुक्षोः। सखेचरत्सहृज्जिह्व उन्मन्यावस्थया तपत्। तपश्वासोच्छ्वासहीनः काश्यां वज्रासनस्थितः। भागीरथ्यां त्रिश्रवणमथाप्लुत्य साष्टाङ्गयोगं युञ्जन्तं तं सकलमुनयः प्रेक्ष्य सिद्धासनस्थं। नत्वाष्टाङ्गैः परतरधिया खेचरीमुद्रयैककुम्भोद्युक्तं
च गुरुपरतानादसिद्धोत्समाधिं भवान् परात्मास्ति न मर्त्यबालः सद्धर्मगुप्त्यै विधृतावतारः प्राक्शङ्कराचार्यमतोऽपि लुप्तः सन्न्यास एनं वितनोतु तिष्ये कष्टोत्थाद्यन्तवत्स्पर्शभूभोगसुरतात्मभिः उच्छिन्नोऽध्यात्मसौख्याज्ञैरयं कलिहतात्मभिः भीरुग्रे सुलभक्षेमे कलौ सन्न्यासवर्त्मना अध्यात्मपरमानन्दं भगवन् दातुमर्हसि इत्याश्रुत्योक्तमाचार्यं वृत्वा कृष्णसरस्वतीं ततः सन्न्यास्य भून्नाम्ना स नृसिंहसरस्वती न्यस्तसूत्रशिखोरेजे न्यस्तसर्वैषणो वशी सन्न्यस्ताखिलसङ्कल्पः सन्न्यासी निर्ममोऽद्वयः सन्न्यासपद्धतिं प्राह मुमुक्षुभ्यो जगद्गुरुः विरजो माञ्छुचिर्देवीं प्रविष्टो हापितैषणः सन्न्यस्तसकलो सूत्रचूडो दण्डी गुरुं भजेत् प्रज्ञानं ब्रह्मायमात्मा ब्रह्म तत्त्वमसीति च अहं ब्रह्मास्मीति महावाक्यान्याप्त्वार्थतो वशी पञ्चीकरणविल्लब्धसंयः शौची स्वधर्मवित् दैवभावो योगपट्टी सन्न्यासी श्रेयसेर्हति गतिज्ञो धारणाभ्यासाज्जीवन्मुच्येत् परात्मदृक् ब्रह्मीभूतस्य गव्यात्मा व्यसुः क्षेप्योपक्रियादिनो इत्युक्त्वा ग्राहयामास सन्न्यासं स्वधिकारिणः ततः प्रभृति सन्न्यासः सम्प्रवृत्तोऽमृतायनः काश्यां पुमर्थवेदार्थान् प्रकाश्योत्तरवर्त्मना मेरुं प्रदक्षिणीकृत्य पूतात्मापि सुशिष्ययुक् तीर्थस्नातो ययौ गङ्गासागरं भक्तगुप्तये कारयित्वा बहिस्पर्शान् बाह्यान् सोऽन्ते दृशं भ्रुवोः प्राणापानौ चखेतुल्यौ यतिभ्यो योगमादिशत् प्रयागेथैत्यसन्न्यासं माधवब्रह्मणे ददौ विभुस्तत्त्वोपदेशं च निजोद्भवभुवं ययौ नामधारक उवाच यत्प्रसादान्नरा मुक्ता अद्वैतामृतवर्षिणः भवन्त्यस्य किमाचार्यैः कोऽयं कृष्णसरस्वती सिद्ध उवाच सान्दीपनिवसिष्ठाद्याः कृष्णरामादिभिर्वृताः गुरवोऽपि तथा जेन वृतः कृष्णसरस्वती मानुष्यं लीलया साद्य सतद्वद्वर्तते न चेत् वर्तेत शङ्करो लोके भवेत्तदनुवर्तितः येनाध्यक्षेण मासूते जगत्तेन न बध्यते असक्तोऽयमुदासीनवत् स्थितः किमुतेतरैः शिष्यो विष्णुः पुरेशस्य विष्णोर्विधिरभूद्विधेः
वसिष्ठस्तस्य शाक्त्योऽस्य व्यासस्तस्य शुकोऽस्य तु गौडपादोऽस्य गोविन्दः शङ्करस्तस्य तस्य तु विश्वरूपस्तस्य बोधज्ञानः सिंहगिरिस्ततः तस्येश्वरो नृसिंहोऽस्य विद्यातीर्थं ततः शिवः तस्य भागीरथीतीर्थं विद्यारण्योऽस्य तस्य तु शिष्यो भून्मलयानन्दो देवतीर्थं सरस्वती यादवेन्द्रोऽस्य तस्यायं शिष्यः कृष्णसरस्वती सर्वे स्वदीक्षाङ्किताख्या जाताः कृष्णसरस्वती पारम्पर्योत्तमो ज्ञानी वृद्धोऽतोऽयं वृतो मुना इति श्रीद्विसाहस्र्यां श्रीगुरुचरिते ज्ञानयोगे श्रीनरसिंहसरस्वत्यवतारकथनं नामाष्टमः। अवधूतचिन्तन श्रीगुरुदेवदत्त।